कुचेलनामा भवतः सतीत्यतां गतः सान्दीपनिमन्दिरे द्विजः त्वदेकरागेण दलादिनिःस्पृहो दिनानि निन्ये प्रशमी गृहाश्रमी समानशीलापि तदीयवल्लभा तथैव नो चित्तजयं समेयुषी कदाचिदूचे बतवृत्तिलब्धये रमापते किं न सखा निषेव्यते इतीरितोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकाद्ययो वहन् पटान्ते पृथुकानुपायनं गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैभ्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापरिवृतिं तवातिसंभावनया तु किं पुनः प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कथय पुरा कृतं यदीन्दनार्थं गुरुदारचोदितैरपर्तुवशं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथकं बलादता प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमाद् रमाकिलोपेत्य करं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखं बता परिद्युर्द्रविणं विनाययौ विचित्ररूपस्तव कल्वनुग्रहः यदीत्ययाचिष्यमदास्यदच्युतो वदामि भाग्यं किमिति व्रजन्नसो त्वदुक्तिलीलास्मितमग्नदि पुनः क्रमादपश्यन् मणिदीप्रमालयं किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः सदर्श वल्लभां सखीपरीतां मणिहेमभूषितां बुभोदत्पत्करुणां महाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोद्धृतं ययौ त्वमेव मापूरितभक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गदाम् मरुत्पुराधीश हरस्व मे गदाम् कुचेलना।